पद्मकयुवळीभूता तपनोडुपमण्डला पद्मरागशिलादर्शा परिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यज्ञाधीरतनत्सदा शुद्धविद्याङ्कुराकारा दिवपङ्कीर्योज्ज्वला कर्पूरवीटिकामोदा समाकर्षदिगन्धरा निजसल्लापमाधुर्या विनिर्भर्त्सितगच्छभि मन्दस्मितप्रभापूरा मज्जत्कामेशमानसा अनाकलितसादृश्या चुबुकश्रीविराजिता कामेशबद्धमाङ्गल्या सूत्रशोभितगन्धरा कनकाङ्गदकेयूरा कमनीयभुजान्विता रत्नक्रैवेयचिन्ताका लोलमुक्ताफलान्विता कामेश्वर प्रेमरत्ना मणिप्रतिपनस्तनी नाभ्यालवालरोमाली लता फलकुचत्वयी लक्ष्यरोमलता तारा दासमुन्नेयमध्यमा स्तनभारदलन्मध्या भट्टबन्ध्रवलित्रया अरुणारुणकौसुम्बा वस्त्रपास्वत्कटीतटी रत्नकिङ्किणिकारम्या रसनादामभूषिता कामेशज्ञातसौभाग्या मार्तवोरुद्वयान्विता माणिक्यमकुटाकारा जानुद्वयविराजिता इन्द्रगोपपरीक्षिप्ता स्मरधूणाभजङ्गिका गूढगुल्फा गूर्मपृष्ठा जयष्णु प्रपदान्विता नगतीदिति सञ्जन्ना नमज्जनतमो गुणा पदद्वय प्रभाजाला पराकृतसरोरुहा सिञ्जानमणिमञ्जीरा मण्डितश्रीपदाम्बुजा मराळी मन्दकमणा महालावण्यसेवती सर्वारुणानवज्ञाङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदं भवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्काता स्तूयमानात्मवैभवा भण्डासुरवधोद्युक्ता शक्तिसेना समन्विता सम्पत्करी समारूढा सिन्दूरव्रजसेविता अश्वारूढाधिष्ठिता स्वकोटिकोटिविरावृता चक्रराजरथारूढा सर्वायुधपरिष्कृता गिरेयचक्ररथारूढा मन्त्रिणी परिसेविता गिरिचक्ररथारूढा दण्डनाथा पुरस्कृता ज्वालामालिनिकाक्षिप्ता वह्निप्राकारमध्यपा भण्डसैन्यवधोद्युक्ता शक्तिविक्रमहर्षिता नित्या पराक्रमाडोपा निरीक्षणसमुत्सुका भण्डपुत्रवधोद्युक्ता बाला विक्रमनन्दिता मन्त्रिण्यम्बा विरसिता विशङ्कवददोषिता विशुद्धप्राणहरणा वाराही वीर्यनन्दिता कामेश्वरमुखालोका कल्पितश्रीगणेश्वर महागणेश निर्विण्णा विघ्नयन्त्रप्रहर्षिता भण्डासुरेन्द्र निर्मुक्ता शस्त्रप्रत्यर्षवर्षिणी कराङ्गुलीनकोत्पन्ना नारायणदशाकृति महापाशुपदार्थाग्नि निर्दग्धासुरसैनिका कामेश्वर स्थिर्दग्धा सपण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुतवैभवा हरणेत्राग्नि सन्दग्धा कामसञ्जीवनौषधि श्रीमद्वाग्भवकूटैका स्वरूपमुखपङ्कजा खण्डादकडिपर्यन्ता मध्यकूटस्वरूपिणी शक्तिकूटैकतापन्ना कट्यतोपागधारिणी मूलमन्त्रात्मिका मूला कूटत्रयकलेवरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गणा कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तडालस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधासारा विवर्षिणी तडिल्लदा समऋषि चक्रक्रोपरि संस्थिता महाशक्तिकुण्डलिनी विसदन्तुतनीयसी भवानी भावनागम्या भवारण्यकुटारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयावहा साम्भवी शारदाराध्या शर्वाणी सर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिवानना शादोदरी शान्तिमती निराकारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागारागमदनी निर्मदा मदनासिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममदाहन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधसमनी निर्लोभा लोभनाशिनी निसंशया संशयग्नि निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा वेदनाशिनी निर्नासा मृत्युमदनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिपुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुर्गहन्त्री दुःखप्रदा दुष्टदूरा दुराचार शमनी दोषवर्जिता सर्वज्ञा शान्तकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मणि माहेश्वरी महादेवी महालक्ष्मी मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारथी महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायाः क्रमाराध्या महाभैरवभूषिता महेश्वर महाकल्पा महाताण्डवसाक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी सदुषष्टिवचाराढ्या सदुषष्टिकलामयी महासदुषष्टिकोटियोगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मरागसमप्रभा पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी चिन्मयी परमानन्दा विज्ञानगणरूपिणी ध्यानध्यातृध्येयरूपा धर्मा धर्मविवर्जिता विश्वरूपा जागरणी स्वपन्ती तैजसात्मिका शुक्ता प्राज्ञात्मिका दुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारुणी रुद्ररूपा त्रितोदानकरीश्वरी सदाशिवानुगृहता पञ्चकृत्यपरायणा भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभसहोदरी उन्मेषनिमिषोत्पन्ना विपन्नभुवनावली सहस्रशीर्षवदना सहस्राक्षी सहस्रपाद आब्रह्मकीटजननी वर्णाश्रमविदायिनी निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा श्रीमन्दसिन्दूरी कृतपादाब्जधूलिका सकलागमसन्तोषा सुक्तिसम्पुटमौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता नारायणी नादरूपा नामरूपा विवर्जिता ह्रीङ्कारी हृद्मदी हृद्या हेयोपादेयवर्जिता राजराजासिता राजी रम्या राजीवलोचना रञ्जनी रमणी रणकिङ्किणी रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षागती राक्षसग्नी रामा रमणलम्पटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगदीकन्दा करुणारससागरा कलावती कलालापा कान्ता कादम्बरीप्रिया वरदा वामनयना वारुणी मदविकला विश्वादिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रैषी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृत्तिविनिर्मुक्ता क्षेत्रपालसमर्चिता विजया विमला वन्द्या वन्दारूजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संवृताशेषपाषाण्डा सदा सारप्रवर्तिका तापत्रयाग्निसन्दग्धा समाह्लादनचन्द्रिका तरुणी तापसाराध्या धनुमत्यादमोवः सिद्धिसत्पदलक्ष्यार्था सितेकरस्वरूपिणी स्वात्मानन्दलवीभूता ब्रह्माद्यानन्दसन्तति परा प्रत्यक्षिति रूपा पश्यन्ती परदेवता मध्यमा वैखरी रूपा वर्तमानसहंसिका कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररससम्पूर्णा जया जालान्तरस्थिता कोट्याणपीठनिलया बिन्दुमण्डलवासिनी रहोयाः क्रमाराध्या रहस्तर्पणतर्पिता सत्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवता युक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निर्वमा निर्वाणसुखदायिनी नित्या षोडशिकारूपा श्रीखण्डार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्त्याव्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयना कुमुदाह्लादकोमदी भक्तहार्तदमो वेदा भानुमद्भानुसन्तति शिवदूती शिवाराध्या शिवमूर्ति शिवङ्करी शिवप्रिया शिवपरा शिष्टेशा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचात्मगोचरा चिच्छक्तिसेदनारूपा जडशक्तिर्जटात्मिका गायत्री व्यावृति सन्ध्या द्विजवृन्दनिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निशीममयि मानित्या यौवना मदशालिनी मदकूर्णितरक्ताक्षी मतपाटलखण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया कुचला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्ठालया कौलमार्गतत्परसेविता कुमारगणनादाम्बा दृष्टिपुष्टिर्मदिधृति शान्तिस्वस्तिमदिर्कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसनी माता मलयाचलवासिनी सुमुखी नळिनी सुभ्रू शोभना सुरनायिका कालकण्ठी कान्तिमती सूक्ष्मिनी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता आयसान प्रियाभक्सा पशुलोकभयङ्करी अमृतादि महाशक्ति संवृता डाकिनीश्वरी अनहताब्जनिलया श्यामा भावधनद्वया तंस्रोज्ज्वला शलामाला दिगीरारुधिरंसिता कालरात्र्यातिशक्त्यौका वृत्ता स्निग्धौदनप्रिया महावीरेन्द्र वरदा राकिन्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रय संयुता वज्राधिका इदो वेदा डामर्यादिविरावृता रक्तवर्णा मांसनिष्ठा गुणानप्रीतमानसा समस्तभक्तसुखता लाकिन्यम्बा स्वरूपिणी स्वाधिष्ठानां भुजगदा चतुर्वक्त्रमनोहरा शूलात्यायुधसम्पन्ना पीतवर्णातिगर्विता मेधोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्बोधनासक्तसिद्धा साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संसा हंसवती मुख्यशक्तिसमन्विता हरित्राणैकरसिका हाकिनी रूपधारिणी सहस्रलौधपद्मस्था सर्ववर्णोपशोभिता सर्वायुधाधरा शुक्ला संस्थिता सर्वतोमुखी सर्वोदना प्रीतसिद्धा याकिन्यम्बा स्वरूपिणी स्वाहा स्वदा मदिर्मेधा श्रुतिस्मृतिरणुत्तमा पुण्ययुक्ति पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बर्बरालका विमर्शरूपिणी विद्या व्यदादि जगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिसेविता ताम्बूलपूरितमुखी ताडिनी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडाणी मित्ररूपिणी नित्यतृप्ता भक्तिनिधिर्नियन्त्री निखिलेश्वरी मैत्रादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्ति परानिष्ठा प्रज्ञानगणरूपिणी मातृपानालसामत्था मातृकावर्णरूपिणी महाकैलासनिलया मृणालोलता महनीया धियामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कडाक्षकिङ्करी भूता कमला कोटिसेविता शिरस्थिता चन्द्रनीवा बालस्तेन्द्रधनुप्रभा हृदयस्था रविप्रख्या त्रिकोणान्त्रदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी धरान्दोळितदीर्घाक्षी तरहासोजलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिबन्मुख्यराकान्ता तिथिमण्डलपूजिता कलात्मिका कलानादा काव्यालापविनोदिनी शशामार रमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा भावनाकृति अनेककोटिब्रह्माण्डा जननी दिव्यविग्रहा क्लिङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिगजन्वन्द्या त्रिमूर्ति त्रिदैश्वरी सिन्दूरतिलकाञ्चिता उमा शैलेन्द्रधनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिक्षेत्या ज्ञानदा ज्ञानविग्रहा सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी। लोपामुद्दासिता लीला वृत्तब्रह्माण्डमण्डला अदृश्यदृश्यरहिता विज्ञात्री वेदवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिस्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्तिरजा जैत्री लोकयात्राविदायिनी एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैकस्वरूपिणी बृहदी ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भावविवर्जिता सुखाराध्या सुखकरी शोभना सुलभागति राजराजेश्वरी राजदायिनी राजवल्लभा राजकृपा राजपीठ निवेशित निचार्चिता राजलक्ष्मी कोसनादा चतुरङ्गबलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला दीक्षितादैत समनी सर्वलोकवशङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी देशकाला परिच्छिन्ना सर्वहा सर्वमोहिनी सरस्वती शास्त्रमही गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदा शिवपतिप्रदा सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी गुरुनावहाराध्या माया मधुमधीमहि गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेक्षी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायणप्रीता नन्दिविद्यानटेश्वरी नित्या जगतिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रिया लयगरी लज्जारम्भादिवन्दिता भवदादसुधा वृष्टि पापारण्यतवानला सौभाग्यदूलभादूला जरात्मान्तरविप्रभा वाक्याब्धिचन्द्रिका भक्तसिक्तकेकिनि कनाकना रोगपर्वतदम्बोलिर्मृत्युदारुकुटारिका माहेश्वरी महाकाली महाग्रासा महासना अपर्णा चण्डिका चण्डमुण्डा शुरनिषूदिनी शराशरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदा त्रिसुभगा त्र्यम्बिका त्रिगुणात्मिका स्वर्गाभवर्गदा शुद्धा जपा पुष्पनिभाकृति ओजोवती द्विधरा यज्ञरूपा प्रियव्रता दुराराध्या दुरादर्शा पाटली कुसुमप्रिया महदी मेरुनिलया मन्दार कुसुमप्रिया वीराराध्या विराटरूपा विरजा विश्वतोमुखी प्रत्यक्रूपा पराकासा प्राणदा प्राणरूपिणी मार्ताण्डभैरवाराध्या मन्त्रिणी नैसराजितु त्रिपुरेशी जयसेना नित्रैपुण्या परापरा सत्यज्ञानानन्दरूपा सामरस्य परायणा कवर्तिनी कलामाला कामदुःकामरूपिणी कलानिधि काव्यकला रसज्ञा रससेवती पुष्टा पुराधना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योतिः परन्धामा परमाणु परात्परा पासहस्ता पासहन्त्री परमन्त्रविवेदिनी मूर्ता मूर्ता नित्यरुक्ता मुनिमानसहंसिका सत्यवृथा सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणि ब्रह्मजननी बहुरूपा उदासिता प्रसवित्री प्रसन्नाज्ञा प्रतिष्ठा प्रकटाकृति प्राणेश्वरी प्राणदात्री पंसातपीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता व्यप्रसूः मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगग्नि भवचक्रप्रवर्तिनी चन्द्रसारा शास्त्रसारा मन्त्रसारा दलोदरी उदारकीर्तिरुत्थामा वैभवावर्णरूपिणी जन्म मृत्युजरा दत्ता जनविश्रान्तिदायिनी सर्वोभाषिनीश उत्कृष्टा शान्तातीता कलात्मिका गम्भीरा गगनान्तस्था गर्विदा गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रहा कार्यकारणनिर्मुक्ता कामकेली तरङ्गिता कनकनताटङ्का लीला विग्रहधारिणी अजाक्षय विनिर्मुक्ता मुक्ता क्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा त्रयी त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधा सुधरी संसारबन्धनिर्मग्ना समुद्धरणपण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधाराधना दक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वक्रासा विक्रमावा वैष्णवी विष्णुरूपिणी अयो निर्योनि निलया कूटस्था कुलरूपिणी वीरकोष्ठिप्रिया वीरा नैष्क्रम्यानादरूपिणी विज्ञानकलना कलना विदग्ना वैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी सव्या वसव्यमार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्जिता चैतन्यार्पसमाराध्या चैतन्यकुसुमप्रिया। तदोदिता सदा दुष्टा तरुणादित्यपाडला दक्षिणा दक्षिणाराध्या धरस्मेरमुखाम्बुजा कौलिनी केवला नर्या कैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती श्रुति संस्कृतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृति विश्वमाता जगद्धात्री विशालाक्षी विराकिनी प्रकल्पा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतपंसारिसायिनी पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी शाश्वती शाश्वतैश्वर्या सर्वदा शम्भुमोहिनी धराधर सुधाधन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता समात्मिका बन्धुककुसुमप्रज्ञा बाला लीला विनोदिनी सुमङ्गली सुभगरी स्वेष्टाख्या सुहासिनी सुहासिन्यर्चन प्रीता शोभना शुद्धमानसा बिन्दुदर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा शिवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिकण्ठेशी त्रिकोणाम्बा त्रिकोणका अनगादात्मचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासादिशयज्ञाता षडत्वातीतरूपिणी अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका आपालकोपविदिता सर्वानुलङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्तैकरूपिणी ललिताम्बिका श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्तैकरूपिणी ललिताम्बिका श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्तैकरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीवगस्य संवादे श्रीललितारहस्यनामस्तोत्रं सम्पूर्णम्। ॐ धूपं दीपं कर्दमेन प्रजा भूता मयि संभव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीं। श्री ललिता श्री दुर्गा लक्ष्मी सरस्वत्यै नमः। ललिताम्बिकायै नमः। धूपमाघ्रापयामि। आपसृजन्तु स्निग्धानि चिक्रीतवस मे गृहे निज देवीं मातरद्विश्रियं वासय मे कुले आर्द्रां यत्करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेतो महावह। दुर्गा परमेश्वर्यै नमः। प्रत्यक्षदीपं सन्दर्शयामि। धूपदीपानन्तरम् आचमनीयं समर्पयामि। भूर्भुवः सुवः। भूर्भुवः सुवः। मृतोपस्तरणमसि। ॐ प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, ब्रह्मणे स्वाहा। आर्द्रां पुष्करणीं पुष्टिकं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह। श्री दुर्गा लक्ष्मी सरस्वती स्वरूपिणी ललिताम्बिकायै नमः। मधुरभक्ष्यम् अमृतफलं सर्वं महानैवेद्यं निवेदयामि। अमृताविधानमसि आचमनीयं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। भूर्भुवः सुवः। तां महावह जातवेतो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योऽश्वान् विन्देयं पुरुषानहम्। दुर्गालक्ष्मी सरस्वत्यै स्वरूपिणे नमः। राजराजेश्वर्यै नमः। कर्पूरताम्बूलं सुमङ्गलिद्रव्यं ध्याय कर्पूरताम्बूलं निवेदयामि। समस्तोपचारान् समर्पयामि। दीपाराधना। ॐ कात्यायनी। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। वाग्देव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात्। श्री दुर्गा लक्ष्मी सरस्वती स्वरूपिणी ललिताम्बिकायै नमः। सर्वमङ्गलप्राप्त्यर्थं कर्पूरनीराजनं सन्दर्शयामि, आचमनीयं समर्पयामि, रक्ष रक्षां धारयामि। ॐ हर ॐ हर ॐ हर। इन्द्रस्तोमेन पञ्चदशेन मध्यमितं वातेन सह करेण रक्षा रक्षां धारयामि। Wash your hands. You can take some flowers. योऽपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योऽपामायतनं वेद आयतनवान् भवति। वेदोक्तमन्त्रपुष्पं समर्पयामि, सुवर्णपुष्पं समर्पयामि, छत्रचामरादि समस्तराजोपचारान् वेदोपचारान् समर्पयामि। नमस्कारः। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे। प्रकृष्टपापनाशाय अभीष्टफलसिद्धये प्रदक्षिणं करोमि त्वा प्रसीद परमेश्वरी। अन्यथा शरणं नास्ति त्वमेव शरणं मम, तस्मात् कारुण्यभावेन ललिता परमेश्वरी। अनन्तकोटि प्रदक्षिण प्रार्थना नमस्कारान् समर्पयामि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। श्री दुर्गा लक्ष्मी सरस्वती स्वरूपिण्यै नमः। अनंतकोटि प्रदक्षिण प्रार्थना नमस्कारान् समर्पयामि। ओम अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नदातमं इषेत्वोर्जेत्वा पायवस्थोपायवस्थदेवो वः प्रार्पयतु श्रेष्ठतमाय कर्मणे। अग्नायाहि वीतये गृणानो हव्यतातये निहोता सत्सि बर्हिषि शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः। अथातो दर्शपूर्णमासौ व्याख्यास्यामः। प्रातरग्निहोत्रं हुत्वा अन्यमाहवनीयं वृणीय अग्नीनन्वाददाति न गतश्रियोऽन्यमग्निं प्रणयति। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेण मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। अथ दुर्गा लक्ष्मी सरस्वती पूजा समस्त सन्मंगलानि भवन्तु। Okay, now we will continue with Narayaniyam. Let me pin, where is our little girl? Okay. Oh, sorry. Yes, I can see Nivedya now. So you are ready? Yeah, you start speaking. You can't hear. We can't hear you. You are on mute. Oh. Wait. Huh. Yes, sir. I was not able to unmute. Okay, you are able to unmute now? Okay. Yes, sir. Good. We can hear you now. Chalo. Sir, shall I start? Yeah, please start. अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे श्रीमहागणपतये नमः। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावत् पाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। तत्र स्मितलं गोविन्दा गोविन्द पुनत्परानन्दरसात्मकेन तया समासादितभोगलीला श्रीममानन्दफलं प्रपन्ना महान्तमापुर्मदमम्बुजाक्ष विलीयते सौमयिमय्यमायं रमापतिर्विश्वमनोभिराम इति स्म सर्वा कलिताभिमाना निरीक्ष्य गोविन्दतिरोहितोः राधापितां तावद् जातगर्वा अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी तिरोहिते तत्त्वयि जाततापा समं समेता कमलायिताक्ष वने वने त्वां परिमार्दयन्त्य विषादमापुर्भगवन्नपारम् आचूतः चम्पककर्णिकार आमल्लिके मायति बालवल्य वीक्षितो नो हृदयैकचोर इत्यादितास्त्वत्प्रवणाविलेपो निरीक्षितोऽयं सखि पङ्कजाक्ष पुरो ममेत्याकुलमालपन्ते त्वां भावना चक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणी चकार त्वदात्मिकास्ता यमुना तडान्ते तवानुचक्रखिलचेष्टितानि विचित्य भूयोऽपि तथैव मानात् तया विमुक्तां ददृशुश्च राधां ततः समं दापिनी समन्तात् तमोऽवतारावधिमार्गयन्त्या पुनर्विमिश्रा यमुना तडान्ते विषं विलेपुश्च जगुर्गुणांस्ते तथा यथा सङ्कुलमानसानां प्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा त्वं प्रादुरासीरै मन्दहासी सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्यः सहसा तदानीं किं किं न चक्रुप्रमदातिहारात् तत्त्वं गदात् पालय मारुतेश। सहस्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्द। दशकं 68 and 69। तव कृष्णा गोपिका जना प्रमदसङ्कुला कृष्णा पङ्कजेक्षणा अमृतधारया कृष्णा सम्प्लुता इव स्तिमिततां ददो कृष्णा त्वत्पुरोगता तदनुकाचना कृष्णा त्वत्कराम्बुजं सपदि गृह्णति कृष्णा निर्विशङ्कितं घनपयोदरे कृष्णा सन्निधाय सा पुलकसंवृत्ता कृष्णा तस्तुषी चिरं तव विभो परा कृष्णा कोमलं भुजं निजकरान्तरे कृष्णा पर्यवेष्टयत् गलसमुद्गतं कृष्णा प्राणमारुतं प्रतिनिरुन्दति कृष्णा आदिहर्षुला अपगतद्रप्पा कृष्णा कापि कामिनी तव मुखाम्बुजात् कृष्णा पूगचर्वितं प्रतिगृह्यतात् कृष्णा वक्त्रपङ्कजे निदधति गता कृष्णा पूर्णकामताम्। करुणो वने कृष्णा संविहाय माम् अपगतोऽसि का कृष्णा त्वामिहास्पृशेत् इति सरोषया कृष्णा तावदेतया सजललोचनं कृष्णा वीक्षितो भवान् विमोदाकुलै कृष्णा पल्लवी जनैः सममुपागतो कृष्णाया मुने तदे मृदुकुचाम्बरै कृष्णा कल्पितासने कुसुनपासुरे कृष्णा पर्यशोभता कतिविधा कृपा कृष्णा केऽपि सर्वतो हृदयोदया कृष्णा केचिदाश्रुते कतिचिदीदृशा कृष्णा मादृशेष्वपीति अभिहितो भवान् कृष्णा वल्लवी जने। अयि कुमारिका कृष्णा नैव शङ्क्यतां कठिनतामयि कृष्णा प्रेमकातरे। मयि तु चेतसो कृष्णा मूनुवृत्तये कृतमिदं मया कृष्णा इत्यजिवान् भवान्। मयि निशम्यतां कृष्णा जीववल्लभा प्रियतमो जनो कृष्णा नेदृशो मम। नतिहरम्यतां कृष्णा रम्ययामिनीषु अनुपरोधमिति कृष्णा आलपो मुको। इति गिराधिकं कृष्णा मोदमेतुरै व्रजवधूजने कृष्णा साकमारमन्। कलितकौतुको कृष्णा रासखेलने गुरुपुरीपते कृष्णा पाहि मां गदात्। केशपाशधृतकुञ्चिकावृतति सञ्चलन् मकरकुण्डलं हारजालवनमालिका ललितमङ्गरागहनसौरभम्। पीतचेलधृतकाञ्चि काञ्चितमुदञ्चदं सुमणिनूपुरं रासकेलिपरिभूषितं तव हि रूपमीश कलयामहे। तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले गन्धलोलमणिकुण्डले युवतिमण्डले तपरिमण्डले अन्तरा सकलसुन्दरी युगलमिन्दिरा रमण सञ्चरन् मञ्जुलां तदनुरासकेलिमयि कञ्जनाभसमुपादता। वासुदेव तव भासमानमिह रासकेलिरससौरभं दूरतोऽपि खलु नारदागदितमाकलय्य कुतुकाकुला। वेषभूषणविलासपेशलविलासिनी शतसमावृता नागतो युगपदागता वियति वेगतोऽसुरमण्डली। वेणुनादकृतदानदानकलगानरागगतियोजना लोभनीयमृदुपादपातकृततारमेलनमनोहरं पाणिसंक्वणितकङ्करं च मुहुरं सलम्बितकराम्बुजं श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसदम्बरं श्रद्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तने तललिताङ्गहारललिताङ्गहारमणिभूषणे सम्मदेन कृतपुष्पवर्षमलमुन्मिषद्दिविशदाङ्गुलं चिन्मये त्वयि निलीयमानमिव सम्मुमोहसवधूकुलम्। छिन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समवलम्बते स्म तव तान्तिपारमुकुलेक्षणा। काचिदाचलितकुण्डला नवपटीरसारगणसौरभं वञ्चनेन तव सञ्चुचुम्बभुजमञ्चितोरुकुलकाङ्कुरा। कापि गन्धभूयि सन्निधाय निजगन्धमाकुलितकुण्डलं पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम्। इन्दिराविकृतिमन्दिरं पवनसुन्दरं किनटनान्तरे त्वामवाप्य चतुरङ्गना किमुन सम्मदोन्मत्तदशान्तरम्। गानमीश विरतं क्रमेण किल वाक्यमेलनमुपारतं ब्रह्मसम्मदरसाकुला सदसि केवलं न मृदुरङ्गना। नाविदन्नपि च नीविकां किमपि कुण्डलीमपि च पञ्चुलीं ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे। मोदसे विभुवनं विलाप्य विकृतिं समाप्य च ततो विभो केलिसंवृतितनिर्मलाङ्गनवघर्मलेषु सुभगात्मनां मन्मता सवनचेतसां पशुपयोषितां सुकृतचोदिता तावदा कलितमूर्तिराददितमारवीरपरमोत्सवान् केलिफेदपरिलोलिता फिरतिलालिता फिरबलालिफी स्वैरमीशननुसूरजापयसि चारुणामुविकृतिं यदा कारणेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सूनसौरभमये विलेसितविलासिनी शतविमोहनम् कामिनी यामिनीषु खलु कामनीयगणिते भवान् पूर्णसम्मदरसार्णवं कमपि योगिगम्यमनुभावयन् ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीयरूपकमनीयकृष्णपरिपाहि माम् भक्तलोकगमनीयरूपकमनीयकृष्णपरिपाहि माम् भक्तलोकगमनीयरूपकमनीयकृष्णपरिपाहि माम्। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। दशकं 70। इति त्वयिरसाकुलं रमितवल्लभे वल्लभा कथापितुरमम्बिका कमितुरम्बिका कानने समेत्य भवता समं निशिनिषेव्यते दिव्योत्सवं सुखं सुषुकुलग्रसि रजपमुग्रनागस्तदा समुन्मुखमतोन्मुखैरभिहते तस्मिन् बलात् मुञ्चति भवत्पदे न्यप्रतिपाहि पाहीति ते तदा खलु पदा भवान् समुपगम्य पस्पर्शतं बभौ तनुं समुपसाद्य वैद्याधरीं सुदर्शनधरो प्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनीन्द्रमाहसं तैह मां वदुर्वाहसं भवत्पदसमर्पणादमरतां गतोऽस्मीत्यसौ कुर्वन्ति च पदमेयो रजपदं च गोपामुदा तथापि खलु सेना विहरति त्वयि स्त्रीजने जहार तानुगस्सखिलशङ्खचूडो बला अतिद्रुतमनुद्रतास्तमतमुक्तनारीजनं रुरोचितशिरोमणिं हरकृते च तस्या ददा दिनेषु च सुकृज्जने सह वनेषु लीलापरं मनोहरमनोहरं रसितवेणुनादामृतम् अवन्तममरीदृशामृतपारणातायिनं विचिन्त्य मुनालपन् विरहता पिता गोपिका गोचराजहृदकस्ततकश्चित् कष्टदुष्टपददृष्टिररिष्टः निष्ठुराकृतिरपष्टुनाथः तिष्ठते स्म भवते वृषरूपे शाह्वरोदजगति धृतिहारी मूर्तिमेष बृहतीं प्रदधानः पङ्क्तिमाशु परिपूर्य पशूनां छन्दसां निधिमवाप भवन्तं तुङ्गशृङ्गमुखमाशु पियन्तं सङ्गृह्य रपसादपियन्तं भद्ररूपमपि दैत्यमभद्रं मर्तयन्नमति यः सुरलोकम् चित्रमद्य भगवन् वृषघातात् सुस्थिराजनिदृशस्थिरुर्व्यां वर्तते च वृषचेतसि भूयान् मोदयित्य सुरैस्त्वम् औक्षकानि परिधावदूरं वीक्षतामयं होक्षुभिः इत्थमातहसितैः सह गोपैः गेहगस्त्वमववात पुरेश। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। दशकं 71। यज्ञेषु सर्वेषु विनाविकेशी केशी सपूजेक्षितुरिष्टबन्धु सिन्धुजावापीति भ्रमत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपा गन्धर्वतामेष कृतोऽपि रूक्षैः। नादी समुद्वीथित सर्वलोका भवद्विलोकावधिगोपवाणी प्रमद्य पाप पुनरापतत्वं ताक्षापिताङ्ग्रेस्तवताक्षेषा चिक्षेपवक्षो भुवि नामपादं त्रिकोपदाघातकदां निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रवञ्चयन्नस्य कृपाञ्जलं राक् अमुं च चिक्षेपितदूरदूरं समूर्जितोऽपि ह्यतिमूर्जितेन क्रोधोष्मणाघातितुमाकुतस्त्वां त्वं बाहदण्डे कृतदीश्च बाहा दण्डं यथास्तस्य मुखे तदानीं तद्वृत्तिरुक्तश्वसनो गतासु सप्तिपवन्नव्ययमैक्यमागात् नालम्भमात्रेण पशुसुराणां प्रासादकेनैवाशुमेधे कृते त्वया हर्षवशात् सुरेन्द्र त्वां तुष्टुव केशवनामधेयं कंसाय केशौरिस्तत्त्वमुक्त्वा तं तत्त्वदोत्कं प्रतिरुध्य वाचा भ्रातेन केशक्षपणावसाने श्रीनारदेन त्वमपि कदापि गोपैः समगान्नान्ते निलायन क्रीडनलोलुपं त्वां मयात्मजप्रापदुरन्तमायुं व्योमापितो व्योमचरोपरोधि सचोरपालावल्लवेषु चोरायितो गोपशिशून् पशूंश्च गुहासु कृत्वापि तदेशिलाहि तया च बुद्ध्वा परिमार्गितोः एवं बुधैश्चाल्पकेलुपेदैः पदे पदे नूतनयन्न सीमा परात्मरूपिन् भवनेश पाय सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। Sir, done. Yeah, thank you. Thank you. One minute, huh? Yeah. Om. ॐ तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योऽश्वादेयं पुरुषानहम् आवाहनं न जानामि न जानामि विसर्जनं पूजाविधिं न जानामि क्षमस्व परमेश्वरी। श्री दुर्गा लक्ष्मी सरस्वती स्वरूपिणी ललिताम्बिकायै नमः। समस्तोपचारान् समर्पयामि। ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेण मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। दुर्जनः सज्जनो भूयात्, सज्जनः शान्तिमाप्नुयात्। शान्तो मुच्येत बन्धेभ्यः, मुक्तश्चान्याद् विमोचयेत्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला, तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलं, सर्वतो जयमङ्गलं, सर्वतो जयमङ्गलम्। अनेन दुर्गा लक्ष्मी सरस्वती स्वरूपिणी ललिताम्बिका त्रिपुरसुन्दरी प्रसाद सिद्ध्यर्थं प्रसादेन अस्माकं सर्वेषां सहकुटुम्बानाम् एतत् समूहस्थानाम् आगतानाम् अनागतानां सर्वेषां भक्तमहाजनानां सर्वेषां भारतीयानां विश्वमानवानां सहकुटुम्बानां क्षेमाभिवृद्धिश्च भूयातिति भवन्तो महान्तोऽनुगृह्णन्तु। तथास्तु। समस्तसन्मङ्गलानि भवन्तु। तथास्तु। उत्तरोत्तराभिवृद्धिरस्तु। तथास्तु। उत्तरे कर्मण्यविघ्नमस्तु। तथास्तु। Madhu, you are there? Madhu, can you unmute? Are you able to unmute? Wait, where are you? I think Madhu is. Not there. I think Madhu is again, he's been having a lot of net problems. Anyway, on his behalf, on the behalf of Hiranandani Estate Ayyappa Puja, thank all of you all. We are really blessed to have doing this, and everyone very, very regularly with a lot of commitment, lot of Shraddha Bhakti connecting to this, and in this auspicious time of Navaratri. Today is the first day, so we all request that be safe, be very careful while traveling. Let the goddess give us lot of strength to manage this difficult times and give calmness to our mind. With this, we will conclude today's first day of Navaratri Puja. As mentioned earlier, every day we have Vishnu Sahasranamam chanting. We have been doing it from 1st of September. By God's grace, that is continuing every day, evening 6:30. But for Navaratri period, we are going to chant Vishnu Sahasranamam and Lalita Sahasranamam. The link is the same. It will be only in Zoom. It will not be there in YouTube. We will not send a separate link. The same Zoom link you can connect evening 6 o'clock to 7 o'clock. For this 9 days, we will have Vishnu Sahasranamam and Lalita Sahasranamam chanting. Yeah? Thank you very much, and we will now meet next Saturday with again Devi Puja only. Next Saturday we will be doing Saraswati Puja. Okay, and wish you all a very, very happy Navaratri. Let Goddess bless you. Sarve bhavantu sukhinah, sarve santu niramayaah, sarve bhadrani pashyantu, ma kaschid dukkha bhag bhavet. Om Shanti Shanti Shanti. Sorry, I missed out. Thank you very much, Durga ji, for taking over and chanting very nicely. You chanted the Lalita Sahasranamam. Thank you very much. And our little Nivedya, as usual, is the best when it comes to Narayaniya. Thank you very much. We will again, I will end this and we will restart for the Vedanta class.